कवीन्द्राणां चेतः कमलवनबालातपरुचिम् कवीन्द्राणां चेतः कमलवनबालातपरुचिम् कवीन्द्राणां चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी कवीन्द्राणां चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी कवीन्द्राणां चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी। नेक्स्ट सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि संचिन्तयति यः वशिन्याद्याभिस्त्वां सह जननि संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी
वदनकमला वदनकमला मोदमधुरैः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः सवित्रेभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः सावित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः नेक्स्ट तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य त्रस्य द्वनहरिण शालीननयनाः भवन्त्यस्य त्रस्य द्वनहरिण शालीननयनाः भवन्त्यस्य त्रस्य द्वनहरिण शालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य त्रस्य द्वनहरिण शालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य त्रस्य द्वनहरिण शालीननयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा नेक्स्ट
मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो कुचयुगमधस्तस्य तदधो मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् हरमहिषिते मन्मथकलाम् हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघो नयति वनिता इत्यतिलघो ससद्यः संक्षोभं नयति वनिता इत्यतिलघो त्रिलोकीमप्याशो भ्रमयति रवीन्दुस्तनयुगाम् भ्रमयति रवीन्दुस्तनयुगाम् त्रिलोकीमप्याशो भ्रमयति रवीन्दुस्तनयुगाम् मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघो त्रिलोकीमप्याशो भ्रमयति रवीन्दुस्तनयुगाम् मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससद्यः संक्षोभं नयति वनिता इत्यतिलघो त्रिलोकीमप्याशो भ्रमयति रवीन्दुस्तनयुगाम् नेक्स्ट किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् किरणनिकुरुम्बामृतरसम् किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः हिमकरशिलामूर्तिमिव यः हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या
सुखयति सुधाधारसिरया सुखयति सुधाधारसिरया ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया किरन्ते मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया किरन्ते मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया ಒಮ್ಮೆ ರೂಢಿ ಮಾಡಿಕೊಳ್ಳೋಣ. ಕವೀಂದ್ರಾಣಾಂ ಚೇತಃ ಕಮಲವನಬಾಲಾತಪರುಚಿಂ ಭಜಂತೆ ಯೇ ಸಂತಃ ಕತಿಚಿದರುಣಾಮೇವ ಭವತೀಂ ವಿರಿಂಚಿ ಪ್ರೇಯಸ್ಯಾಹ तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सावित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य ध्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघो त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्ते मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया।